सहस्राख्यसहस्रपात् तवोऽहं विश्वतोरुत्पादिष्टिसाङ्कुलं पुरुषवेदैकं तरवं यद्भूतं यद्ब्रह्म प्रसादस्तस्येजानः यदन्नेनातरोहरे एतावानश्च महिमः त्रिपादोतपदे पुर्जः पादोः विश्वानि भूतानि त्रिपादस्यामृतं दिवे यज्ञेन यज्ञवनं देवः तानि धर्माणि प्रथमाज्ञाः ते हराकं मयमानस्य यत्र पूर्वेः आध्यासन्ति देवाः ॐ यस्तेः अन्नो वेदद्वद्रदाय कदा पूजपृष्ठति विश्वामान्यक कात्यामदासभा यं तयाः विजातहत्रुदेवताजातहत्वदा मन्यकेन्द्रोः मन्नुरेवाचा देवो मन्नरः तावरणो जातवेदाः मन्यविद्याय देवानो धीर्यावागिनो मन्योतपादारतोजाः अदेहे मन्यो जास्त्रवेः यापदादाभ्याभ्याहशत्रोहुन्न उग्रं देवाजोः गन्मारोद्रे पदेवजन्म एकदत्तम् एकोः पमानजं विजं वीरं जेजादे अकर्तपुष्टयाः यमन्तं गोजं विगाय कुन्दय विजेतुचन्द्रायमानव प्रभोः भवस्माकं मन्योरिपावाहेह तं तृष्टनमुपयं गमागोतमस्तभ्यं दत्तामृतमन्योः देवदाः दात्रपराः अपलायन्ताम् ॐ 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 उग्रं वीरमहाविष्णं जलन्तं सर्वतोमुखं नरसिंहं विष्णुं भद्रं मृत्यो नमाम्यहम् ॐ वेङ्कटेशो वासुदेवो भक्त्यन्नो विचक्रमः शङ्करणं चिदस्य शेषाद्रिपतिरेवच जनार्दनं पद्मनाभो वेङ्कटाचलवासन सृष्टिकर्तो जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोवदेकर्णो केशवो गणज्ञा प्रभो वामनस्येव नारायणः हरिप्रिय श्रीधरपुण्डरीकाक्षो जगपतिवो सुतो हरे श्री नरसिंहो महासिंहो सूत्राकारवराधना नमानाथो मीवत्ता भूतलपुरुषोत्तम तोलकक्रप्रियश्चान्तः ब्रह्मादीनामरप्रदा प्रीणदीधरभूतानां वैकुण्ठगणाधना श्रीरामोराभक्तस्य भून्देकमुपजा भूतावासो गिरावास श्रीनिवासस्य पदे अच्युतानन्दगोविन्दो विष्णुरवेङ्कटनायक सर्वदेवैकशरणं सर्वदेवैकदैवतं नमस्तदेव कवचं सर्वदेह विकामणिः श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः ॐ श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः ॐ श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः हरिः ॐ पादस्नान प्रभुतवे वरवन्दातङ्गमादिकिलाः कुम्भो जाते वेपाटनादिकवडो प्रत्येकवद्राहिताः श्रीमत्कण्ठीरवाजः प्रथमं तारिताराकिदूरा प्रथितस्तस्मानजान्त प्रविष्टमनसा भाविदाना कृन्दैः लक्ष्मीकान्त समन्ततो विग्रहन् देवेरुत्तेकमं पश्यानुत्तमः वस्तुदूरदर्भ पात्रं सुतो विष्णुमः यद्रोषोत्तरदक्षिणे दुर्लभ्रान्तो जिदाद्दिस्प्रदा तज्ज्योतो ममैपुलिकविदा ब्रह्मेणत्वोत्कराः हरिः ॐ श्रीमद्विष्णङ्गनिष्ठान् त्रिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रयोध्याचार्यपादो ज्वलज्वलज्वलतत्पाठवस्मान्मन्थो वाचामध्यप्रणेन्द्रियं त्रिभुवनमविदां जालदा शारदीन्द्रोस्मा भद्रक्तितस्मिः दवालिसकुपा प्रेमभारं बभार उत्कण्ठा पुण्डगोलः लजविहितां जस्तसेवानरुद्धः प्राज्ञात्मज्ञानदोदां दतमततमनो मूलिरत्नावलीनां उद्यात्मिद्यप्रयण्डां दिनजनिकरो याप्करो कावकाशो विप्रब्धीमो भुजयो विविधजनकरां भागदाढ्यप्रगामे वीरोदार्य गदाग्रां भयमियनुमतं वागिदेवो विदद्यात् दद्यात् ज्ञाननेतां यदि वरमहितो भूमिपुंसाः मणिर्मे संदारो तापनित्यो पदमदहञ्चेयः ताम्बपूरा प्रोद्यद्विज्ञानवद्यः दुगे मणिकिरणो त्रीणिदं पूरिनाजः त्रिवस्त्रां कादिमाजो चिततरतरडा श्रीदानन्दतीर्थः श्रीर्याम्भो
दीर्घविन्द्यात् पवनविमतं भूरिमे भूतिहेतुः मूर्धन्ये सौन्दर्यमे दृढतरमिगते भज्यते बन्धवाजः केत्रे धात्रे सुगानां परिति भूमि भुजद्रात्रे सुभद्रे अत्यन्तं तन्ददन्दं परितपदवगे अन्तसन्तापवाचः अस्माकं भक्तिमेकां भगवतः भजते माधवस्यातवायुः सा ब्रोड्नां वीरदुर्गः प्रभवगणवो भूरिभो वृद्धिभूते प्रादिष्ट भूरिभूणां प्रमदि ममिमो वीतिमभ्रे बभुवे येनभ्रो विभ्रमस्ते भ्रमरिदुपजं प्रभुपतास्यात् भ्रान्ते वेदापवाचः श्रुतिभय ममिभो मोक्षतो भायविक्षुन् एवं वा त्वं भजन्ते तुलं पशुरा नादकं दैत्रतेजं वाचन्ते वासुरस्रे सहसाचरिते चामरे चारवेदः वैकुण्ठे कण्ठरत्नः तिरहतिरकान्तितारुण्यलीला लावण्य